प्रिय मित्रों नमस्कार। आज यम द्वितीया एवं भाई दूज है। आज के दिन यम स्तोत्र एवं यमुना स्तोत्र का पाठ करना चाहिए। आइए आज के वीडियो में हम दोनों स्तोत्र प्रस्तुत करते हैं। आप सभी प्रकार के संकट निवारण के लिए एवं भाई बहन की सुरक्षा के लिए इन स्तोत्रों को अवश्य श्रवण करें। आइए पाठ शुरू करते हैं। यम स्तोत्रम श्रीनारायण उवाच हरेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सुपुलका यमं पुनरुवाच सा सावित्री उवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं श्रोत्रीणां च वक्तॄणां जन्ममृत्युजराहरं दानाञ्च व्रतानाञ्च सिद्धीनां तपसां परं योगानाञ्च वेदानां सेवनं कीर्तनं हरेः मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं मूढां मामबलां तात वेदविदाम्बरः शुभकर्मविपाकञ्च श्रुतं नृणां मनोहरं कर्माशुभाविपाकञ्च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजञ्च वेदोक्तेन स्तवेन च सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा धर्मांसं यं सुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम सतनमिति तं प्रणमाम्यहं येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपकालेन तं कृतान्तं नमाम्यहं बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम् अतीव दुर्निवार्यञ्च तं कालं प्रणमाम्यहं तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः जीविनां कर्मफलदं तं यमं प्रणमाम्यहं स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहं यज्जन्म ब्रह्मणे वंशे ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म ब्रह्मवंशं नमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने यमस्तां विष्णुभजनं कर्मपाकमुवाचः इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात्तस्य भयं नास्ति सर्वपापात्रमुच्यते महापापे यदि पठेत् नित्यं भक्त्या च नारद यमः करोति तं शुद्धं कायव्यूहेन निश्चितं। श्रीब्रह्मवैवर्ते महापुराणे प्रकृतिखण्डे नारद नारायण संवादे सावित्रीकृत यमस्तोत्रं सम्पूर्णम्। श्रीयमुना कवचं मान्धातोवाच यमुनायाः कृष्णराज्ञ्याः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् शृणुराजन्महामते कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः
स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामा भ्रूभङ्गदेशञ्च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवामांशसम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमश्वसा कन्धराञ्च हृदयं मे महानदी कृष्णप्रिया पातु पृष्ठं तटिनि मे भुजद्वयं श्रोणे तटं च शुश्रोणे कटिं मे चारुदर्शना ऊरुद्वयं तु रम्भोरु जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया इदं श्रीयमुनायाश्च कवचं परमाद्भुतं 10 वारं पठेद्भक्त्या निर्धनो धनवान् भवेत् 3 मासैः पठेद्धीमान् ब्रह्मचारी मितासनः सर्वराज्याधिपत्यञ्च प्राप्यते नात्र संशयः 10,000 नित्यं 3 मासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। नारायण उवाच हरेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सुपुलका यमं पुनरुवाच सा सावित्री उवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं श्रोत्रीणां च वक्तॄणां जन्ममृत्युजराहरं दानाञ्च व्रतानाञ्च सिद्धीनां तपसां परं योगानाञ्च वेदानां सेवनं कीर्तनं हरेः मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं मूढां मामबलां तात वेदविदाम्बरः शुभकर्मविपाकञ्च श्रुतं नृणां मनोहरं कर्माशुभाविपाकञ्च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजञ्च वेदोक्तेन स्तवेन च सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा धर्मान् संयं सुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम सतनमिति तं प्रणमाम्यहं येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपकालेन तं कृतान्तं नमाम्यहं बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम् अतीव दुर्निवार्यञ्च तं कालं प्रणमाम्यहं तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः जीविनां कर्मफलदं तं यमं प्रणमाम्यहं स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो यस्य
पुत्रो मित्रो नमाम्यहं। यज्जन्म ब्रह्मणे वंशे ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म ब्रह्मवंशं नमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने। यमस्तां विष्णुभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात्मुच्यते। महापापे यदि पठेत् नित्यं भक्त्या च नारद यमः करोति तं शुद्धं कायव्यूहेन निश्चितम्। श्री ब्रह्मवैवर्ते महापुराणे प्रकृतिखंडे नारद नारायण संवादे सावित्रीकृत यमस्तोत्रं सम्पूर्णम्। श्री यमुना कवचम्। मान्धातोवाच यमुनायाः कृष्णराज्ञ्याः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् शृणुराजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामा भ्रूभङ्गदेशञ्च नासिकां नाकवासिनी। कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवामांशसम्भूता पातु कर्णद्वयं मम। अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका। यमश्वसा कन्धराञ्च हृदयं मे महानदी। कृष्णप्रिया पातु पृष्ठं तटिनि मे भुजद्वयं। श्रोणे तटं च शुश्रोणे कटिं मे चारुदर्शना। ऊरुद्वयं तु रम्भोरु जानुनी त्वङ्घ्रिभेदिनी। गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी। अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया। इदं श्रीयमुनायाश्च कवचं परमाद्भुतं 10 वारं पठेद्भक्त्या निर्धनो धनवान् भवेत्। 3 मासैः पठेद्धीमान् ब्रह्मचारीमितासनः। सर्वराज्याधिपत्यञ्च प्राप्यते नात्र संशयः। 10,000 नित्यं 3 मासावधिभक्तितः। यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। नारायण उवाच हरेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सुपुलका यमं पुनरुवाच सा। सावित्री उवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं श्रोत्रीणां च वक्तॄणां जन्ममृत्युजराहरं। दानां च व्रतानां च सिद्धीनां तपसां परं योगानां च वेदानां सेवनं कीर्तनं हरेः। मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं। भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं। मूढां मामबलां तात वेदवेदविदां वरः
शुभकर्मविपाकञ्च श्रुतं नृणां मनोहरं कर्माशुभाविपाकञ्च तन्मे व्याख्यातुमर्हसि इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजञ्च वेदोक्तेन स्तवेन च। सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा धर्मान् संयं सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम सतनमिति तं प्रणमाम्यहम्। येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपकालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां। विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम् अतीव दुर्निवार्यञ्च तं कालं प्रणमाम्यहम्। तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः जीविनां कर्मफलदं तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहम्। यज्जन्म ब्रह्मणे वंशे ज्वलन्तं ब्रह्मतेजसा यो ध्यायति परमं ब्रह्म ब्रह्मवंशं नमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने यमस्तां विष्णुभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात् तस्य भयं नास्ति सर्वपापात्मुच्यते। महापापे यदि पठेत् नित्यं भक्त्या च नारद यमः करोति तं शुद्धं कायव्यूहेन निश्चितम्। श्रीब्रह्मवैवर्ते महापुराणे प्रकृतिखण्डे नारदनारायणसंवादे सावित्रीकृतयमस्तोत्रं सम्पूर्णम्। श्रीयमुनाकवचं मान्धातोवाच यमुनायाः कृष्णराज्ञ्याः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् शृणुराजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामा भ्रूभङ्गदेशञ्च नासिकां नाकवासिनी। कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवामांशसम्भूता पातु कर्णद्वयं मम। अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमश्वसा कन्धराञ्च हृदयं मे महानदी। कृष्णप्रिया पातु पृष्ठं तटिनि मे भुजद्वयं श्रोणे तटं च शुश्रोणे कटिं मे चारुदर्शना। ऊरुद्वयं तु रम्भोरु जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी। अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया। इदं श्रीयमुनायाश्च कवचं परमाद्भुतं
10 पठेद् भक्त्या निर्धनो धनवान् भवेत्। 3 मासैः पठेद् धीमान् ब्रह्मचारीमितासनः। सर्वराज्याधिपत्यञ्च प्राप्यते नात्र संशयः। 10,000 नित्यं 3 मासावधिभक्तितः। यः पठेत् प्रयतो भूत्वा तस्य किं न जायते। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। नारायण उवाच हरेरुत्कीर्तनं श्रुत्वा सावित्रीयमवक्त्रतः। साश्रुनेत्रा सुपुलका यमं पुनरुवाच सा। सावित्री उवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं। श्रोत्रीणां च वक्तॄणां जन्ममृत्युजराहरं। दानाञ्च व्रतानाञ्च सिद्धीनां तपसां परं। योगानाञ्च वेदानां सेवनं कीर्तनं हरेः। मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं। भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं। मूढां मामबलां तात वेदविदां वरः। शुभकर्मविपाकञ्च श्रुतं नृणां मनोहरं। कर्माशुभाविपाकञ्च तन्मे व्याख्यातुमर्हसि। इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा। तुष्टावधर्मराजञ्च वेदोक्तेन स्तवेन च। सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा। धर्मान् संयं सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः। अतो यन्नाम सतनमिति तं प्रणमाम्यहम्। येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं। कर्मानुरूपकालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे। नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां। विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम्। अतीव दुर्निवार्यञ्च तं कालं प्रणमाम्यहम्। तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः। जीविनां कर्मफलदं तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहम्। यज्जन्म ब्रह्मणे वंशे ज्वलन्तं ब्रह्मतेजसा। यो ध्यायति परमं ब्रह्म ब्रह्मवंशं नमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने। यमस्तां विष्णुभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत्। यमात्तस्य भयं नास्ति सर्वपापात्मुच्यते। महापापे यदि पठेत् नित्यं भक्त्या च नारद। यमः करोति तं शुद्धं कायव्यूहेन निश्चितम्। श्रीब्रह्मवैवर्ते महापुराणे प्रकृतिखण्डे नारदनारायण संवादे सावित्रीकृतयमस्तोत्रं सम्पूर्णम्। श्रीयमुनाकवचम्। मान्धातोवाच यमुनायाः कृष्णराज्ञ्याः कवचं सर्वतोमलं। देहि मह्यं महाभाग धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां। चतुष्पदार्थदं साक्षात् शृणुराजन्महामते।
कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामा भ्रूभङ्गदेशञ्च नासिकां नाकवासिनी कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवामांशसम्भूता पातु कर्णद्वयं मम अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका यमश्वसा कन्धराञ्च हृदयं मे महानदी कृष्णप्रिया पातु पृष्ठं तटिनि मे भुजद्वयं श्रोणे तटं च शुश्रोणे कटिं मे चारुदर्शना ऊरुद्वयं तु रम्भोरु जानुनी त्वङ्घ्रिभेदिनी गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया इदं श्रीयमुनायाश्च कवचं परमाद्भुतं 10 वारं पठेद्भक्त्या निर्धनो धनवान् भवेत् त्रिभिर्मासैः पठेद्धीमान् ब्रह्मचारीमितासनः सर्वराज्याधिपत्यञ्च प्राप्यते नात्र संशयः 10,000 नित्यं त्रिमासावधिभक्तितः यः पठेत् प्रयतो भूत्वा तस्य किं किं न जायते यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत् अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभं। नारायण उवाच हरेरुत्कीर्तनं श्रुत्वा सावित्री यमवक्त्रतः साश्रुनेत्रा सुपुलका यमं पुनरुवाच सा सावित्री उवाच हरेरुत्कीर्तनं धर्म स्वकुलोद्धारककारणं श्रोत्रीणां च वक्तॄणां जन्ममृत्युजराहरं दानाञ्च व्रतानाञ्च सिद्धीनां तपसां परं योगानाञ्च वेदानां सेवनं कीर्तनं हरेः मुक्तत्वममरत्वं वा सर्वसिद्धित्वमेव वा श्रीकृष्णसेवनस्यैव कलां नार्हन्ति षोडशीं भजामि केन विधिना श्रीकृष्णं प्रकृतेः परं मूढां मामबलां तात वेदवेदविदां वरः शुभकर्मविपाकञ्च श्रुतं नृणां मनोहरं कर्माशुभाविपाकञ्च तन्मे व्याख्यातुरमर्हसि इत्युक्त्वा सा सती ब्रह्मन् भक्तिनम्रात्मकन्धरा तुष्टावधर्मराजञ्च वेदोक्तेन स्तवेन च सावित्री उवाच तपसा धर्ममाराध्य पुष्करे भास्वरः पुरा धर्मान् संयं सुतं प्राप धर्मराजं नमाम्यहं समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम सतनमिति तं प्रणमाम्यहं येनान्तश्च कृतो विश्वे सर्वेषां जीविनां परं कर्मानुरूपकालेन तं कृतान्तं नमाम्यहं बिभर्ति दण्डं दण्ड्याय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वकर्मणां विश्वे यः कलयत्येव सर्वायुश्चापि सन्ततम् अतीव दुर्निवार्यञ्च तं कालं प्रणमाम्यहं तपस्वी वैष्णवो धर्मो संयमी विजितेन्द्रियः
जीविनां कर्मफलदं तं यमं प्रणमाम्यहं। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्। पापिनं क्लेशदो यस्य पुत्रो मित्रो नमाम्यहं। यज्जन्म ब्रह्मणे वंशे ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परमं ब्रह्म ब्रह्मवंशं नमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनाम यमं मुने। यमस्तां विष्णुभजनं कर्मपाकमुवाचः। इदं यमाष्टकं नित्यं प्रातरुत्थाय यः पठेत् यमात्तस्य भयं नास्ति सर्वपापात्मुच्यते। महापापे यदि पठेत् नित्यं भक्त्या च नारद यमः करोति तं शुद्धं कायव्यूहेन निश्चितम्। श्री ब्रह्मवैवर्ते महापुराणे प्रकृतिखंडे नारद नारायण संवादे सावित्रीकृत यमस्तोत्रं सम्पूर्णम्। श्री यमुना कवचम्। मान्धातोवाच यमुनायाः कृष्णराज्ञ्याः कवचं सर्वतोमलं देहि मह्यं महाभाग धारयिष्याम्यहं सदा। सौभरिरुवाच यमुनायाश्च कवचं सर्वरक्षाकरं नृणां चतुष्पदार्थदं साक्षात् शृणुराजन्महामते। कृष्णां चतुर्भुजां श्यामां पुण्डरीकदलेक्षणां रथस्थां सुन्दरीं ध्यात्वा धारयेत् कवचं ततः। स्नातः पूर्वमुखो मौनी कृतसन्ध्यः कुशासने कुशैर्बद्धशिखो विप्रः पठेद्वै स्वस्तिकासनः। यमुना मे शिरः पातु कृष्णानेत्रद्वयं सदा श्यामा भ्रूभङ्गदेशञ्च नासिकां नाकवासिनी। कपोलौ पातु मे साक्षात् परमानन्दरूपिणी कृष्णवामांशसम्भूता पातु कर्णद्वयं मम। अधरौ पातु कालिन्दी चिबुकं सूर्यकन्यका। यमश्वसा कन्धराञ्च हृदयं मे महानदी। कृष्णप्रिया पातु पृष्ठं तटिनि मे भुजद्वयं। श्रोणे तटं च शुश्रोणे कटिं मे चारुदर्शना। ऊरुद्वयं तु रम्भोरु जानुनी त्वङ्घ्रिभेदिनी। गुल्फौ रासेश्वरी पातु पादौ पापप्रहारिणी। अन्तर्बहिरधश्चोर्ध्वं दिशासु विदिशासु च समन्तात् पातु जगतः परिपूर्णतमप्रिया। इदं श्रीयमुनायाश्च कवचं परमाद्भुतं 10 वारं पठेद्भक्त्या निर्धनो धनवान् भवेत्। 3 मासैः पठेद्धीमान् ब्रह्मचारीमितासनः। सर्वराज्याधिपत्यं च प्राप्यते नात्र संशयः। 10,000 नित्यं 3 मासावधिभक्तितः। यः पठेत् प्रयतो भूत्वा तस्य किं न जायते। यः पठेत् प्रातरुत्थाय सर्वतीर्थफलं लभेत्। अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। अन्ते व्रजेत् परं धाम गोलोकं योगिदुर्लभम्। गर्गसंहितायां माधुर्यखंडे यमुना कवचम संपूर्णम। प्रिय दर्शकों, आप इसी प्रकार के वीडियो देखने के लिए हमारे चैनल को ज़्यादा से ज़्यादा सब्सक्राइब करें, वीडियो शेयर करें, लाइक करें। जय श्री राम।